11 मुखी हनुमान ज्वाला शत्रु मारण उल्टारी तांत्रिक मंत्र वह दिव्य शक्ति है जो हर प्रकार की शत्रु बाधा, भूत बाधा और नकारात्मक ऊर्जा को जड़ से समाप्त करने का सामर्थ्य रखती है। जब जीवन में अचानक डर, रुकावटें, मानसिक दबाव या बिना कारण समस्याएं बढ़ने लगती हैं, तब यह संकेत होता है कि शत्रु शक्ति या नकारात्मक प्रभाव सक्रिय है। ऐसे समय में 11 मुखी हनुमान जी का ज्वाला स्वरूप जागृत होकर उल्टारी शक्ति के माध्यम से हर तांत्रिक प्रभाव को उसी स्रोत की ओर लौटा देता है। यह मंत्र अग्नि ज्वाला की तरह कार्य करता है जो शत्रु के इरादों को भस्म कर देता है और साधक के चारों ओर एक शक्तिशाली सुरक्षा कवच बना देता है। इस मंत्र को श्रद्धा और विश्वास के साथ सुनने से वातावरण शुद्ध होता है, मन शांत होता है और जीवन में सकारात्मक ऊर्जा का प्रवाह शुरू होता है। यदि आप किसी भी प्रकार की भूत बाधा, शत्रु बाधा या नकारात्मक शक्ति से परेशान हैं, तो आज इस मंत्र को पूरे ध्यान से सुनें, अपनी समस्या हनुमान जी महाराज के चरणों में अर्पित करें और विश्वास रखें कि उनकी कृपा से हर बाधा समाप्त होगी। वीडियो को लाइक करें, चैनल को सब्सक्राइब करें और कमेंट में जय 11 मुखी हनुमान जी अवश्य लिखें, ताकि यह दिव्य ऊर्जा आपके जीवन में स्थायी रूप से बनी रहे। और जो भक्त पूरे श्रद्धा भाव के साथ हनुमान जी महाराज की भक्ति करता है, उसे भक्तों पर कभी संकट नहीं आते हैं। अब हम जो मंत्र उच्चारण पाठ करने वाले हैं, इसे अधूरा ना सुने, इसे पूरा 108 बार श्रवण करें। अब हम मंत्र उच्चारण पाठ प्रारंभ करते हैं। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्ति निष्फलं नाशनाय स्वाहा। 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 ॐ ह्रीं हनुमते नमः शत्रुक्रूतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्तिनिष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुक्रूतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्ति निष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्ति निष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्ति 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 निष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः शत्रुकृतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्ति निष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकूतदुष्टशक्ति निष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः। शत्रुकृतदुष्टशक्ति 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 निष्फलं नाशनाय स्वाहा। ॐ ह्रीं हनुमते नमः शत्रुकृतदुष्टशक्तिनिष्फलं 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 नाशनाय स्वाहा।